हरिः ओं शिवो महेश्वरः शम्भुः पिनाकेश शशिशेखरः वामदेवो विरूपाक्षः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्ठो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेषु श्रीकण्ठः शिवाप्रियः उग्रः कपाले कामारी अन्धकासुरसूदनः गङ्गाधरललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्दोलितविग्रहः श्यामप्रियः सर्वमयस्त्रयीमूर्तिरणीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रसदाशिवः विश्वेश्वरो वीरभद्रो गणनाथो प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो अनघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारातिः भगवान् ब्रह्मदादिवः मृत्युञ्जयः सूक्ष्मतनुः जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनाजनकस्तारुविक्रमः रुद्रो भूतपतिस्थानुः हरिर्बुद्ध्यो अष्टमूर्तिरणेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुर्धारुणो द्रविणप्रदः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तविधव्यग्रो दक्षाध्वरः रोहरः भगनेत्रविधव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः।